गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात् हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिंधो मत्कार्यं साधय प्रभो। Ram Ram Ram. Welcome to all of you for today's class of learning to chant Vishnu Sahasranama Stotram. I guess in the last class we started learning from the first shloka of Vishnu Sahasranama, Vishwam Vishnu Vashatkaro. From there, earlier to that we learned 30 plus shlokas of Purva Pitika. We also did a learning session, chanting session that we did. Many of you did practice, and many of us also learned to corrected some of the mistakes. In today's class, we will just revisit the shlokas that we learned in the last class and then learn the new shlokas. Just before that, only the dhyana shlokas. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। शिवानी। भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि गहनो यस्य वास्तेयमब्धिः अन्तस्थै यस्य विश्वं सुरनरखगगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानां
आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम्। चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः। Yes, we had learnt till here. From next, we will learn the next few shlokas. ईश्वरो विक्रमी धन्वी ईश्वरो विक्रमी धन्वी ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः मेधावी विक्रमः क्रमः मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः अनुत्तमो दुराधर्षः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् कृतज्ञः कृतिरात्मवान् कृतज्ञः कृतिरात्मवान्। Let's see each letter by letter. Ishvaro, E is dirgha. Ishvaro, Vikrami, K and Ra, Kra. Vikrami, Mi is dirgha. Dhanvi, Dha is Mahaprana.
half na and va. V is dirgha. V dirgha. Medhavi dha mahaprana and dirgha. Medhavi vikramah kramah. Since visarga is followed by kakara, vikramah kramah. That's how we pronounce vikramah kramah. In both the places ka and ra, kra, vikramah kramah. Second line, anuttamo, anutta. There is two tas there. Ta, anuttamo, duradharshah, dha mahaprana, duradharshah, kritagnyah, kritiratmavan. Again, since visarga followed by kakara, kritagnyah, kritiratmavan. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्. अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्. सुरेशः शरणं शर्म सुरेशः शरणं शर्म सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः. विश्वरेताः प्रजाभवः विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः अहः संवत्सरो व्यालः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः. प्रत्ययः सर्वदर्शनः प्रत्ययः सर्वदर्शनः. सुरेशः शरणं visarga followed by shakara, hence it will be Sureshah sharanam. Additional shakara comes there. Sureshah sharanam sharma vishwaretah prajabhavah. Bha mahaprana vishwaretah prajabhavah. We have seen many examples for till now where visarga followed by pakara. We chant it as vishwaretah prajabhavah. Ahaha samvatsaro vyalaha. Ahas samvatsaro vyalaha. There is two sa there. Sa. Ahas samvatsaro vyalaha. Sa samvatsaro. That's how we chant it. It is not samvatsaro. Samvatsaro. Ahas samvatsaro vyalaha. Pratyayah sarvadarshanah. Pratyayah sarvadarshanah. Pratyayah sarvadarshanah. सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः. सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः
सुरेश शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सुरेश शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सुरेश शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः अजः सर्वेश्वरः सिद्धः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः सिद्धिः सर्वादिरच्युतः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा वृषा कपिरमेयात्मा वृषा कपिरमेयात्मा सर्वयोगविनिसृतः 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 अजः सर्वेश्वरः अजः सर्वेश्वरः अजः सर्वेश्वरः सिद्धः अजः सर्वेश्वरः सिद्धः. You have to note that there is additional sakara in both the places. Ajas sarveshwarah siddhah. Ajas sarveshwarah siddhah. So you have to stress on the sakara. Dha is mahaprana. Siddhah. Siddhah. Then in this next pada, siddhihi. Again, dha is mahaprana. Siddhihi sarvadirachyutah. Again, sakara comes there in place of visarga. Siddhis sarvadirachyutah. Achyutah. Ra, half cha, ya, and ukara. Achyutah, chu. That means, so cha and ya should be very clearly pronounced. It is not achyutah, it is achyu. The yakara also should be heard very clearly. That's how it needs to be pronounced. Second line, vrisha kapira meyatma, ta and ma, tma. Sarva yoga vinisritah. Again, sa is double there. Two sakara, sritah. Vinisritah. अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः
अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यः वसुर्वसुमनः सत्यः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः समात्मा सम्मितः समः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः अमोघः पुण्डरीकाक्षः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः वृषकर्मा वृषाकृतिः वृषकर्मा वृषाकृतिः वसुर्वसुमनाः सत्यः and after na there is visarga, hence it is when we combine and chant vasur vasumanas satyah, there are two sakaras there. Samatma sammita samah, so you have to note in all the places samatma ta and matma, sammitah two mas there, and samah again two sas. Samatma sammita samah. Amogha gha mahaprana followed by visarga, and then visarga followed by pakara. Amogha pundari kakshah, ri is dirgha. Pundari kakshah vrishakarma vrishakritihi. Vasur vasumana satyah samatma sammitas samah. वसुर्वसुमनः सत्यः समात्मा सम्मितः समः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः वसुर्वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः रुद्रो बहुशिरा बभ्रुः रुद्रो बहुशिरा
बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः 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 अमृतशाश्वतस्थाणुः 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 वरारोहो महातपाः वरारोहो महातपाः वरारोहो महातपाः I guess in the previous shloka we saw many sakaras in the previous 2-3 shlokas, shloka number 11 and shloka number 12. In this here we are seeing shakara, which is double. Rudro bahushira babruhu. Babruhu bha mahaprana babruhu bha and bha mahaprana rakara and ukara babruhu visarga. विश्वयोनिः शुचिश्रवाः विश्वयोनिःशुचिश्रवाः shakara becomes double there विश्वयोनिःशुचिश्रवाः va is dirgha followed by visarga विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः था महाप्राण अमृतः शाश्वतस्थाणुः Amrita, so here there is double sha, Amrita Shashwata, again here sha, Shashwatasthānuhu Vararoho Mahatapaha, again pa, here it is Dirgha followed by Visarga, Mahatapaha. Rudro Bahushira Babruhu Vishwayonishuchishravaha. रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतशाश्वतस्थाणुः वरारोहो महातपाः अमृतशाश्वतस्थाणुः वरारोहो महातपाः अमृतशाश्वतस्थाणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतशाश्वतस्थाणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतशाश्वतस्थाणुः वरारोहो महातपाः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतशाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः सर्वगः सर्वविद्भानुः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदो वेदविदव्यङ्गः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः वेदाङ्गो
कविः वेदांगो वेदवित् कविः सर्वगः सर्वविद्भानुः सर्वगः सर्वविद्भानुः bha is mahaprana since visarga followed by sakara sarvagas sarva there it is double two sakaras there sarva vidbhanuh vidbhanuh half the and bha vidbhanuh vishwakseno shakara it is sha and sa very you have to we have to distinguish between sha and sa vishwakseno ka is also to be heard विश्वक्सेनः विश्वक्सेनो जनार्दनः वेदो वेद विद व्यङ्गः वेदांगो वेदवित् कविः in all this vyangah vedangah it is nga kha ka ga ga nga and along with that is ga nga veda vid vyangah vedangah सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदांगो वेदवित् कविः वेदो वेदविदव्यङ्गः वेदांगो वेदवित् कविः वेदो वेदविदव्यङ्गः वेदांगो वेदवित् कविः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदांगो वेदवित् कविः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदांगो वेदवित् कविः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदांगो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षः लोकाध्यक्षः सुराध्यक्षः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः धर्माध्यक्षः कृताकृतः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुरात्मा चतुर्व्यूहः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः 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 लोकाध्यक्षः अधमः प्रण लोकाध्यक्षः सुराध्यक्षः when we combine and chant लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः again here visarga followed by kakara धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुरात्मा th and ma and it is dirgha chaturatma चतुर्व्यूहः व य
रेफा and ukara. Chaturvyuha, refa, vakara and ya. Chaturvyuha, ha and followed by visarga. Chaturdamshtraha, chatur again refa, dakara, sha, ta and ra, all four letters. Chaturdamshtraha, chaturbhujaha. Now therefore visarga followed by chakara, hence it will become sha. Chaturdamshtrash chaturbhujaha. One common mistake which most of us do here is it becomes sa, scha, scha. Chaturdamshtrash chaturbhujaha. Sakara comes. We have to consciously tell the shakara there. Chaturdamshtrash chaturbhujaha. That's how we need to be chanting. लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः. I guess I forgot to mention the Bha Mahaprana there. So in Chaturbhujaha, Bha is Mahaprana. So we could be telling properly. Dhanyavadaha. लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता भ्राजिष्णुर्भोजनं भोक्ता भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः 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 अनघो विजयो जेता अनघो विजयो जेता अनघो विजयो जेता विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः भ्राजिष्णुः भा is Mahaprana and it is Dirgha. भ्राजिष्णुः भोजनम भ्राजिष्णुर भोजनम रेफा comes there. भ्राजिष्णुर भोक्ता again Bha is Mahaprana. There are three Mahapranas there. Pronounce all very clearly. भ्राजिष्णुर भोक्ता सहिष्णुर्जगदादिजः सहिष्णुः जगदादिजः विसर्गा becomes refa there. सहिष्णुर्जगदादिजः अनघो घा महाप्राण विजयो जेता विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः
भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुः। उपेन्द्रो वामनः प्रांशुः। उपेन्द्रो वामनः प्रांशुः। अमोघः शुचिरूर्जितः। अमोघः शुचिरोर्जितः। अमोघः शुचिरोर्जितः। अतीन्द्रः संग्रहः सर्गः। अतीन्द्रः संग्रहः सर्गः। अतीन्द्रः संग्रहः सर्गः। धृतात्मा नियमो यमः। धृतात्मा नियमो यमः। धृतात्मा नियमो यमः। उपेन्द्रो वामनः प्रांशुः वामनः प्रांशुः। अमोघः शुचिरूर्जितः अमोघः शुचिरूर्जितः। अतीन्द्रः संग्रहः सर्गः अतीन्द्रः संग्रहः सर्गः। Note the double sakaras in both the places. Atindra sangrahah sargah. Dhritatma, dha mahaprana, dhritatma, both are dirgha, ta and ma. Niyamo, yamah, ma followed by visarga. Upendro vamanah pramshuhu amoghah शुचिरूर्जितः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरोर्जितः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरोर्जितः। अतीन्द्रः संग्रहः सर्गः धृतात्मा नियमो यमः। अतीन्द्रः संग्रहः सर्गः धृतात्मा नियमो यमः। अतीन्द्रः संग्रहः सर्गः धृतात्मा नियमो यमः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः। अतीन्द्रः संग्रहः सर्गः
धृतात्मा नियमो यमः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी। वेद्यो वैद्यः सदा योगी। वेद्यो वैद्यः सदा योगी। वीरः माधवो मधुः। वीरः माधवो मधुः। वीरः माधवो मधुः। अतीन्द्रियो महामायः। अतीन्द्रियो महामायः। अतीन्द्रियो महामायः। महोत्साहो महाबलः। महोत्साहो महाबलः। महोत्साहो महाबलः। वेद्यो वैद्यः सदा योगी. When we join and chant Vaidyas Sada Yogi, Vedyo Vaidyas Sada Yogi, Gi is Dirgha, Gi, Viraha, Madhavo, Madhuhu, Dha in both the places is Mahaprana. Madhavo, Madhuhu, Atindriyo, Mahamayah, Mahotsaho, Mahabalah. Comparatively, this is easier shloka, so we can chant it clearly. Vedyo Vaidyas Sada Yogi Viraha Madhavo Madhuhu. वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायः महोत्साहो महाबलः। अतीन्द्रियो महामायः महोत्साहो महाबलः। अतीन्द्रियो महामायः महोत्साहो महाबलः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायः महोत्साहो महाबलः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायः महोत्साहो महाबलः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायः महोत्साहो महाबलः। महाबुद्धिर्महावीर्यः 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 महाशक्तिर्महातेजः
महाशक्तिर्महाद्युतिः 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 अनिर्देश्य वपुः श्रीमान् अनिर्देश्य वपुः श्रीमान् अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् अमेयात्मा महाद्रिधृक् अमेयात्मा महाद्रिधृक् महाबुद्धिः धामः प्रण महावीर्यः visargas, and when we combine and chant it becomes refa. Mahabuddhir mahaviryah mahashaktir mahadyutihi mahashaktihi mahadyutihi mahashaktir mahadyutihi. The is the and ya dyu. Mahashaktir mahadyutihi anirdeshya vapuhu shriman. Visarga followed by shakara. When we combine and chant, additional shakara comes there. अनिर्देश्य वपुश्रीमान अमेयात्मा महाद्रि धृक महाद्रि द एंड र अगेन धृक ध महाप्राण महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् महेश्वासो महीभर्ता महेश्वासो महीभर्ता महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः श्रीनिवासः सताङ्गतिः श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः अनिरुद्धः सुरानन्दः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः गोविन्दो गोविदाम्पतिः गोविन्दो गोविदाम्पतिः महेश्वासः महेश्वासो महीभर्ता भामहाप्राण महीभर्ता श्रीनिवासः सताङ्गतिः सताङ्गतिः
Srinivasa Satangatihi, additional sakara, and then Satangatihi kakagaganga. Srinivasa Satangatihi. Aniruddha dha mahaprana Suranandaha. So Visarga, in the place of Visarga, additional sakara comes. Aniruddha Suranandaha Govindo Govidam Patihi. So in the second word here of the fourth pada, it is Govidam. There is no another. It is not Govindam. It is Govidam. Govindo Govidam Patihi. महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः. So with the new shlokas, we will stop there at 20. We will rechant all the shlokas that we learnt today from the 9th one. ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः
अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादिधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः. Still not able to see the presentation deck on the course dashboard. It would be great if you can download it. Okay, I will just check if the why the text is not script is not updated. I'll remind to update the script. Up to which shloka did we learn, sir? Okay, first last class we learned up to 8 shloka number 8. Today we learned till 20 shlokas number 20. Is it Suvastara or Samvatsara? I don't know which shloka. Let's go Samvatsara. I'm trying to see where did we see it. Ahas Samvatsaro. This is Ahas Samvatsaro. I guess I'm assuming this is a question somebody has asked. Shloka number 10. Suresha Sharanam Sharma Vishwaretah Prajabhavaha Ahas Samvatsaro Vyalaha. I'm assuming that's the question. Okay, where is the question? I'm not. Shloka 13. Babhruhu is B doubling. Babhruhu. No, there is no doubling there. Babhruhu. Ba and Bha. There is no doubling. There are two letters, two different letters. Rudro Bahushira Babhruhu. Bha, that's all. Bha Mahaprana. Babhruhu. Okay. And that was one. Verse 13, second line. Shashvata Sthanuhu. S is missing. Okay. Shashvata Sthanu. Correct. So somebody has pointed it out. Amrita Shashvata Sthanu. Shashvata Sthanu. Shashvata Sthanu. Yes, I will cross check. I guess there is one Sakara missing there. Somebody noted very well. I will correct the Amrita Shashvata Sthanu. Let me go back and check here. I don't know how that mistake happened. Correct. There is Sakara which is missing there. Additional Sakara that should come there. Shashvata Sthanuhu. I will correct that. Dhanyavadaha for correcting it. I'm unable to attend the class, so I have registered fresh and joined the class, but my previous attendance is not available in the Vyoma app. So please rectify the same and oblige. That is okay. So do not worry about the attendance. So here definitely there is no marks for the attendance as long as you have attended the class or you are able to see the recording, which is definitely okay, should be okay. So look at how do we kind of learn the shlokas. So please, all the previous shlokas, all the previous sessions are uploaded on either on the course page or also on the YouTube. Please learn the shlokas of the previous classes. Okay, it's already 8. I will see the other shlokas, other questions maybe in the next class.
sorry that it is already late. We will end the class here. I don't know where I am. Here. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। Ram Ram Ram. Kshamyatam. I guess 5-6 minutes late. We are delayed today. Hopefully in the next class we'll try to finish on time. Dhanyavadah. See you all in the next class. Ram Ram Ram.